तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिळितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिळितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिळितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिळितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिळितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिळितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिळितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिळितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिळितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळितपार्श्वं परचिता यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळितपार्श्वं परचिता यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळितपार्श्वं परचिता यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळितपार्श्वं परचिता यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळितपार्श्वं परचिता यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळितपार्श्वं परचिता यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळितपार्श्वं परचिता यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळितपार्श्वं परचिता यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिळितपार्श्वं परचिता यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिळितपार्श्वं परचिता यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिळितपार्श्वं परचिता यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिळितपार्श्वं परचिता यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिळितपार्श्वं परचिता यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिळितपार्श्वं परचिता यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिळितपार्श्वं परचिता यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिळितपार्श्वं परचिता यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिळितपार्श्वं परचिता यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिळितपार्श्वं परचिता यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिळितपार्श्वं परचिता यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिळितपार्श्वं परचिता यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भुवन्दे परिमिलितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषय निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भुवन्दे परिमिलितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भुवन्दे परिमिलितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भुवन्दे परिमिलितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भुवन्दे परिमिलितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भुवन्दे परिमिलितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भुवन्दे परिमिलितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भुवन्दे परिमिलितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भुवन्दे परिमिलितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भुवन्दे परिमिलितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भुवन्दे परिमिलितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भुवन्दे परिमिलितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भुवन्दे परिमिलितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भुवन्दे परिमिलितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भुवन्दे परिमिलितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भुवन्दे परिमिलितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भुवन्दे परिमिलितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भुवन्दे परिमिलितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भुवन्दे परिमिलितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भुवन्दे परिमिलितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपलशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळतपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपलशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळतपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपलशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळतपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपलशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळतपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपलशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळतपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपलशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळतपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपलशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळतपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपलशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिळतपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपलशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिळतपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपलशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिळतपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपलशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिळतपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपलशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिळतपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपलशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिळतपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपलशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिळतपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपलशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिळतपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपलशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिळतपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपलशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिळतपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपलशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिळतपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपलशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिळतपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपलशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिळतपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परिमिलितपार्श्वं परचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळितपार्श्वं परचिता यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळितपार्श्वं परचिता यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति हि बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळितपार्श्वं परचिता यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळितपार्श्वं परचिता यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळितपार्श्वं परचिता यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळितपार्श्वं परचिता यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळितपार्श्वं परचिता यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळितपार्श्वं परचिता यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळितपार्श्वं परचिता यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळितपार्श्वं परचिता यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळितपार्श्वं परचिता यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळितपार्श्वं परचिता यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळितपार्श्वं परचिता यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळितपार्श्वं परचिता यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळितपार्श्वं परचिता यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळितपार्श्वं परचिता यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळितपार्श्वं परचिता यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळितपार्श्वं परचिता यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळितपार्श्वं परचिता यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भु वन्दे परमिळितपार्श्वं परचिता यमाराध्यान् भक्त्या रविशशिशुचीनामाविषये निरालोके लोके निवसति बालोकभुवने। तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भुवन्दे परिमिलितपार्श्वं परिचित यमाराध्यान् भक्त्या रविशशिशुचीनामाविषय निरालोके लोके निवसति बालोकभुवने।